Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam Dashakam 49 Sloka 2. तत्र उपनन्द अभिध तत्र उपनन्द अभिध तत्रोपनन्दाभिध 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 गोपवर्यः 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 तत्रोपनन्दाभिध गोपवर्यः तत्रोपनन्दाभिध गोपवर्यः तत्रोपनन्दाभिध गोपवर्यः जगौ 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 भवत् प्रेरणया एव भवत् प्रेरणया एव भवत् प्रेरणयैव भवत् प्रेरणयैव भवत् प्रेरणयैव नूनं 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 जगौ भवत् प्रेरणयैव नूनं जगौ भवत् प्रेरणयैव नूनं जगौ भवत् प्रेरणयैव नूनं तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनं तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनं तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्याम् इतः प्रतीच्याम् इतः प्रतीच्याम् इतः प्रतीच्याम् इतः प्रतीच्याम् विपिनं मनोज्ञम् विपिनं मनोज्ञम् विपिनं मनोज्ञम् इतः प्रतीच्याम् विपिनं मनोज्ञम् इतः प्रतीच्याम् विपिनं मनोज्ञम् इतः प्रतीच्याम् विपिनं मनोज्ञम् वृन्दावनं नाम वृन्दावनं नाम वृन्दावनं नाम विराजति इति विराजत इति विराजतीति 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 वृन्दावनं नाम विराजतीति वृन्दावनं नाम विराजतीति वृन्दावनं नाम विराजतीति इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति तत्रोपनन्दाभिध गोपवर्यः जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं
वृन्दावनं नाम विराजतीति।